श्रीमद्वाल्मीकिरामायणं युद्धकाण्डम् 1+100तमः सर्गः। शक्त्या निपातितं दृष्ट्वा रावणेन बलीयसा लक्ष्मणं समरे शूरं शोणितओघपरिप्लुतं स दत्त्वा तुमुलं युद्धं रावणस्य दुरात्मनः विसृजन्येव बाणओघान् सुषेणम् इदम् अब्रवीत् एष रावणवीर्येण लक्ष्मणः पतितो भुवि सर्पवत् चेष्टते वीरः मम शोकम् उदीरयन् शोणित आर्द्रम् इमं वीरं प्राणैः प्रियतरं मम पश्यतो मम का शक्तिः योद्धुं पर्याकुलात्मनः अयं च समरश्लाघी भ्राता मे शुभलक्षणः यदि पञ्चत्वमापन्नः प्राणैः मे किं सुखेन वा लज्जति इव हि मे वीर्यं भ्रश्यति इव कराद्धनुः सायका व्यवसीदन्ति दृष्टिः बाष्पवशं गता अवसीदन्ति गात्राणि स्वप्नयाने नृणाम् इव चिन्ता मे वर्धते तीव्रा मुमुषापि च जायते भ्रातरं निहतं दृष्ट्वा रावणेन दुरात्मना विष्ठनन्तं तु दुःखार्थं मर्मणि अभिहितं भृशं राघवः भ्रातरं दृष्ट्वा प्रियं प्राणं बहिश्चरं दुःखेन महताविष्टः ध्यानशोकपरायणः परं विषादम् आपन्नः विललाप आकुल इन्द्रियः भ्रातरं निहतं दृष्ट्वा लक्ष्मणं रणपांसुषु विजयो अपि हि मे शूर न प्रियाय उपकल्पते अचक्षुर्विषयः चन्द्रः कां प्रीतिं जनयिष्यति किं मे युद्धेन किं प्राणैः युद्धकार्यं न विद्यते यत्र अयं निहतः शेते रणमूर्धनि लक्ष्मणः यथा एव मां वनं यान्तुम् अनुयाति महाद्युतिः अहमपि अनुयास्यामि तथा एव येनं यमक्षयम् इष्टबन्धुजनः नित्यं मांस नित्यम् अनुवृतः इमाम् अवस्थां गमितः राक्षसैः कूटयोधिभिः देशे देशे कलत्राणि देशे देशे च बान्धवाः तं तु देशं न पश्यामि यत्र भ्राता सहोदरः किं नो राज्येन दुर्दर्श लक्ष्मणेन विना मम कथं वक्ष्यामि अहं तु अम्बां सुमित्रां पुत्रवत्सलाम् उपालम्बं न शक्ष्यामि सोढुं दत्तं सुमित्रया किं नो वक्ष्यामि कौसल्या मातरं किं नु कैकेयीं भ्रातरं किं नु वक्ष्यामि शत्रुघ्नं च महाबलं सहतेन वनं यातः विना तेन आगतः कथम् इह एव मरणं श्रेयः न तु बन्धुविगर्हणं किं मया दुष्कृतं कर्म कृतम् अन्यत्र जन्मनि येन मे धार्मिकः भ्राता निगतश्च अग्रतः स्थितः हा भ्रातः मनुजश्रेष्ठ शूराणां प्रवरप्रभो एकाकी किं नु मां त्यक्त्वा परलोकाय गच्छसि विलपन्तं च मां भ्रातः किमर्थं न अवभाषसे उत्तिष्ठ पश्य किं शेषे दीनं मां पश्य चक्षुषा शोकार्तस्य प्रमत्तस्य पर्वतेषु वनेषु च विषण्णस्य महाबाहो सम् आश्वासयिता मम रामम् एवं ब्रुवाणं तु शोकव्याकुलित इन्द्रियम् आश्वासयन् उवाच इदं सुषेणः परमं वचः त्यज इमां नरशार्दूल बुद्धिं वैक्लव्यकारिणं शोकसञ्जननीं चिन्तां तुल्यां बाणैश्चमूमुखे नैव पञ्चत्वम् आपन्नः लक्ष्मणः लक्ष्मीवर्धनः न हि अस्य विकृतं वक्त्रं न च श्यामत्वम् आगतं सुप्रभं च प्रसन्नं च मुखम् अस्य निरीच्यतां पद्मपत्रलतलौ हस्तौ सुप्रसन्ने च लोचने न ईदृशं दृश्यते रूपं गत असूनां विशाम्पते विषादं मा कृता वीर सप्राणः अयम् अरिन्दम आख्याति तु प्रसुप्तस्य स्रस्तगात्रस्य भूतले स उत्श्वासं हृदयं वीर कम्पमानं मुहुर्मुहुः एवमुक्त्वा महाप्राज्ञः सुषेणः राघवं वचः समीपस्थम् उवाच इदं हनुमन्तं महाकपिं सौम्य शीघ्रम् इतो गत्वा पर्वतं हि महोदयं पूर्वं तु कथितः यो असौ वीर जाम्बवता तव दक्षिणे शिखरे जाता महौषधिम् इह आनय विशल्यकरणीं नाम्ना सावर्ण्यकरणीं तथा सञ्जीवकरणीं वीरं सन्दानीं च महौषधीं सञ्जीवनार्थं वीरस्य लक्ष्मणस्य त्वम् आनय इत्येवमुक्तः हनुमान् गत्वा च ओषधिपर्वतं चिताम् अभ्यागमत् श्रीमान् अजानन्स्ताः महोषधीः तस्य बुद्धिः समुत्पन्ना मारुतेः अमितवोजसः इदमेव गमिष्यामि गृहीत्वा शिखरं गिरेः अस्मिंस्तु शिखरे जाताम् औषधीं तां सुखावहां प्रेत अर्खेण अवगच्छामि
सुषेणः हि एवमब्रवीत् अगृह्य यदि गच्छामि विशल्य करणीमहं काल अत्ययेन दोषः स्यात् वैक्लव्यं च महद्भवेत् इति सञ्चिन्त्य हनुमान् गत्वा क्षिप्रं महाबलः आसाद्य पर्वतश्रेष्ठं प्रकम्प्य गिरेः शिरः फुल्लनानातरुगणं समुत्पाट्य महाबलः गृहीत्वा हर्षार्दूलः हस्ताभ्यां सम् अतोलयत् स नीलम् इव जीमूतं तोयपूर्णं नभस्थलात् उत्पपात गृहीत्वा तु हनुमान् शिखरं गिरेः समागम्य महावेगः सन्न्यस्य शिखरं गिरेः विश्रम्य किञ्चित् हनुमान् सुषेणम् इदम् अब्रवीत् ओषधीः न अवगच्छामि ताः अहं हरिपुङ्गव तदिदं शिखरं कृष्णं गिरेः तस्य आहृतं मया एवं कथ्यमानं तु प्रशस्य पवनात्मजं सुषेणः वानरश्रेष्ठः जग्राह उत्पाट्य च ओषधीः विस्मितास्तु बभूवुः ते सर्वे वानरपुङ्गवाः दृष्ट्वा तु हनुमत्कर्म सुरैरपि दुष्करं ततः संक्षोदयित्वा ताम् ओषधिं वानरोत्तमः लक्ष्मणस्य ददौ नस्तः सुषेणः सुमहाद्युतिः स शल्यः स सम् आग्राह्य लक्ष्मणः परवीरः विशल्यः विरुजः शीघ्रम् उदतिष्ठत् महीतलात् तम् उत्थितं तु हरयः भूतलात् प्रेक्ष्य लक्ष्मणं साधु साधु इति सुप्रीताः लक्ष्मणं प्रत्यपूजयन् ये हि इति अब्रवीत् रामः लक्ष्मणं परवीरः सस्वजे गाढमालिङ्ग्य बाष्पर्याकुलेक्षणः अब्रवीत् च परिष्वज्य सौमित्रिं राघवः तदा तिष्ठ्या त्वां वीर पश्यामि मरणात् पुनरागतं न हि मे जीवितेन अर्थः सीतया च जयेन वा को हि मे जीवितेन अर्थः त्वयि पञ्चत्वम् आगते इत्येवं ब्रुवतः तस्य राघवस्य महात्मनः खिन्नः शिथिलया वाचा लक्ष्मणः वाक्यमब्रवीत् तां प्रतिज्ञां प्रतिज्ञाय पुरा सत्यपराक्रम लघुः कश्चित् इव असत्त्वः न एवं त्वं वक्तुमर्हसि न हि प्रतिज्ञां कुर्वन्ति विततां सत्यवादिनः लक्ष्मणं हि महत्तु अस्य लक्षणं हि महत्त्वस्य परिज्ञा परिपालनं न नैराश्यम् उपगन्तुं च न अलं ते मत्कृते अनग मदेन रावणस्य अद्य प्रतिज्ञाम् अनुपालय न जीवन् यास्यते शत्रुः तव बाणपतं गतः नर्दतः तीक्ष्णदंष्ट्रस्य सिंहस्य इव महागजः अहं तु वदमिच्छामि शीघ्रम् अस्य दुरात्मनः यावदस्तं न याति एष कृतकर्मा दिवाकरः यदि वदमिच्छसि रावणस्य संख्ये यदि च कृतां हि तव इच्छसि प्रतिज्ञा यदि तव राजसुता अभिलाष आर्य कुरु च वचः मम शीघ्रमद्य वीर इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 1अधिकशततमः सर्गः सीतारामाभ्यां नमः 2अधिकशततमः सर्गः लक्ष्मणेन तु तद्वाक्यम् उक्तं श्रुत्वा च राघवः सन्ददे परवीरग्नः धनुरादाय वीर्यवान् रावणाय शरान् घोरान् विससर्ज च मुमुखे अथ अन्यं रथम् आस्ताय रावणः राक्षसाधिपः अभ्यधावत काकुत्स्थं स्वसर्बानुरिव भास्करं दशग्रीवः रतस्तस्थु रामं वज्रोपमैः शरैः आजगान महाशैलं दाराभिरिव तोयदः दीप्तपावकसङ्काशैः शरैः काञ्चनभूषणैः अभ्यवर्षत् रणे रामः दशग्रीवं समाहितः भूमौ स्थितस्य रामस्य रतस्तस्य च रक्षसः न समं युद्धम् इति आहुः देवगन्धर्वकिन्नराः ततो देववरश्रीमान् श्रुत्वा तेषां वचो अमृतम् आहूय मातलिं शक्रः वचनं च इदम् अब्रवीत् रथेन मम भूमिष्ठं शीघ्रं याहि रघुतममाहूय भूतलं यात कुरु देवहितं महत् इत्युक्तः देवराजेन मातलिः देवसारथिः प्रणम्य शिरसा देवं ततो वचनमब्रवीत् शीघ्रं यास्यामि देवेन्द्र सारथ्यं च करोमि अहं ततो हयैश्च संयोज्य हरितैः चन्दनोत्तमं ततः काञ्चन चित्राङ्गः किङ्किणीशतभूषितः तरुणादित्यसङ्काशः वैडूर्यमय कुबरः सदश्वैः काञ्चन आपीडैः युक्तः श्वेतप्रकीर्णकैः हरिभिः सूर्यसङ्काशैः हेमजालविभूषितैः रुक्मवेणुध्वजः श्रीमान् देवराजरथोवरः देवराजेन सन्तिष्टः रथमारुह्य मातलिः अभ्यवर्तत काकुत्स्थम् अवतीर्य त्रिविष्टपात् अब्रवीत् च स तदा रामं स प्रतोदो
रथे स्थितः प्राञ्जलिर्मातलिः वाक्यं सहस्राक्षस्य सारथिः सहस्राक्षेण काकुस्थ रथो अयं विजयायते दत्तः तव स्महासत्व श्रीमन् शत्रुनिबर्हण इदम् ऐन्द्रं महच्चापं कवचं च अग्निसन्निभं शराश्च आदित्यसङ्काशाः शक्तिश्च विमला शिवा आरुह्य इमं रथं वीर राक्षसं जहीरावणं मया सारथिना देव महेन्द्र इव दानवान् इत्युक्तः सम्परिक्रम्य रथं तम् अभिवाद्य च आरुरोह तदा रामः लोकान् लक्ष्म्या विराजयन् तद्बभौ च अद्भुतं युद्धं द्वैरथं रोमहर्षणं रामस्य च महाबाहो रावणस्य च रक्षसः स गान्धर्वेण गान्धर्वं दैवं दैवेन राघवः अस्त्रं राक्षसराजस्य जगान परम अस्त्रवित् अस्त्रं तु परमं घोरं राक्षसां राक्षसाधिपः ससर्ज परमक्रुद्धः पुनरेव निशाचरः ते रावणधनुर्मुक्ताः शराः काञ्चनभूषणाः अभ्यवर्तन्त काकुस्तं सर्पा भूत्वा महाविशाः ते दीप्तवदना दीप्तं वमन्तः ज्वलनं मकैः राममेव अभ्यवर्तन्त व्याधित आस्या भयानकाः तैः वासुकिः समस्पर्शैः दीप्तभोगैः महाविषैः दिशश्च सन्तताः सर्वाः विदिशः च समावृताः तान् दृष्ट्वा पन्नगान् रामः सम् आपतत् आहवे अस्त्रं गारुत्मतं घोरं प्रादुश्चक्रे भयावहं ते राघवधनुर्मुक्ताः रुक्मपुङ्काः शिखिप्रभाः सुपर्णाः काञ्चना भूत्वा विचेरुः सर्पशत्रवः ते तान् शरान् जग्नुः सर्परूपान् महाजवान् सुपर्णरूपा रामस्य विशिखाः कामरूपिणः अस्त्रे प्रतिगते क्रुद्धः रावणः राक्षसाधिपः अभ्यवर्षत् तदा रामं घोराभिः शरवृष्टिभिः ततः शरसहस्रेण रामम् अक्लिष्टकारिणम् अर्दयित्वा शर ओगेन मातलिं प्रत्यविद्यत चिच्छेदकेतुम् उद्दिश्य शरेण एकेन रावणः पातयित्वा रथोपस्थे रथात् केतुं च काञ्चनम् ऐन्द्रानपि जगान अश्वान् शरजालेन रावणः विषेदुः देवगन्धर्वचारणाः दानवैः सह रामम् आर्तं तदा दृष्ट्वा सिद्धाश्च परमऋषयः व्यथितावा नरेन्द्राश्च बभूवुः स विभीषणाः रामचन्द्रमसं दृष्ट्वा ग्रस्तं रावणराहुणा प्राजापत्यं च नक्षत्रं रोहिणीं शशिनः प्रियां सम् आक्रम्य बुधः तस्थौ प्रजानाम् अहित आवहः सुधूमपरिवृत्त ऊर्मिः प्रज्वलन् इव सागरः उत्पपात तथा क्रुद्धः स्पृशन्निव दिवाकरं शस्त्रवर्णः सुपरुषः मन्दरश्मिः दिवाकरः अदृश्यत कबन्दाङ्कः संसक्तः धूमकेतुना कोशलानां च नक्षत्रं व्यक्तम् इन्द्र अग्निदैवतम् आहत्य अङ्गारकः तस्थौ शिखामपि च अम्बरे दशास्यः विंशतिभुजः प्रगृहीत शरासनः अदृश्य दशग्रीवः मैनाक इव पर्वतः निरस्यमानः रामः तु दशग्रीवेण रक्षसा न अशक्नोत् अभिसन्धातुं सायकान् रणमूर्धनि स कृत्वा भृकुटिं क्रुद्धः किञ्चित् संरक्तलोचनः जगाम सुमहाक्रोधं निर्दहन् इव राक्षसान् तस्य क्रुद्धस्य वदनं दृष्ट्वा रामस्य धीमतः सर्वभूतानि वित्रेसुः प्राकम्पत च मेदिनी सिंहशार्दूलवान् शैलः सञ्चचाल चलद्रुमः बभूव चापि क्षुभिदः समुद्रः सरितांपतिः कराश्च खरनिर्घोषाः गगने परुषागनाः औत्पत्तिकाश्च नर्दन्तः समन्तात् परिचक्रमुः रामं दृष्ट्वा सुसंक्रुद्धम् उत्पातान् चैव दारुणान् वित्रेसुः सर्वभूतानि रावणस्य अभवद्भयं विमानस्थाः तदा देवाः गन्धर्वाश्च महोरगाः ऋषिदानव दैत्याश्च गरुत्मन्तश्च केचराः ददृशुः ते तदा युद्धं संस्थितं नानाप्रहरणैः भीमैः शूरयः युध्यतोः उचुः सुरासुराः सर्वे तदा विग्रहम् आगताः प्रेक्षमाणाः महायुद्धं वाक्यं भक्त्या प्रहृष्टवत् दशग्रीवं जयेति आहुः असुराः समवस्थिताः देवा रामम् अथ ऊचस्ते
त्वं जय इति पुनः पुनः। एतस्मिन् अन्तरे क्रोधाद् राघवस्य च रावणः प्रहर्तुकामः दुष्टात्मा स्पृशन् प्रहरणं महत् वज्रसारं महानादं सर्वशत्रुनिबर्हणं शैलशृङ्गनिभैः कूटैः चित्तदृष्टिभयावहं सधूमम् इव तीक्ष्ण अग्रं युगान्त अग्निचयोपमम् अतिरौद्रम् अनासाध्यं कालेन अपि दुरासदं त्रासनं सर्वभूतानां धारणं वेदनं तथा प्रदीप्त इव रोषेण शूलं जग्राह रावणः तत्शूलं परमक्रुद्धः जग्राह युधिवीर्यवान् अनेकैः समरे शूरैः राक्षसैः परिवारितः समुद्यम्य महाकायः ननाद युधिभैरवं संरक्तनयनः रोषात् स्वसैन्यम् अभिहर्षयन् पृथिवीं च अन्तरिक्षं च दिशश्च दिशः तथा प्राकम्पयत् तदा शब्दः राक्षसेन्द्रस्य दारुणः अतिकायस्य नादेन तेन तस्य दुरात्मनः सर्वभूतानि वित्रेषु सागरश्च प्रचुक्षुभे स गृहीत्वा महावीर्यः शूलं तद् रावणो महत् विनद्य सुमहानादं रामं परशम् अब्रवीत् शूलो अयं वज्रसारः ते राम रोषात् मया उद्यतः तव भ्रातृसहायस्य सद्य प्राणान् हरिष्यति राक्षसाम् अद्य शूराणां निहतानां चमोमुखे त्वां निहत्य रणश्लाघिन् करोमि तरसा समं तिष्ठ इदानीं निहन्मि त्वां एष शूलेन राघव एवमुक्त्वा चिक्षेप तत्शूलं राक्षसाधिपः तद् रावणकरात् मुक्तं विद्युन्माला समावृतम् अष्टघण्टं महानादं वियत् गतम् अशोभत तत्शूलं राघवः दृष्ट्वा ज्वलन्तं घोरदर्शनं ससर्ज विशिकान् रामः चापमायम्य वीर्यवान् आपतन्तं शर ओगेन वारयामास राघवः उत्पतन्तं युगान्त अग्निं जलौगैरिव वासवः निर्ददाह सतान् बाणान् रामकार्मुकनिःसृतान् रावणस्य महान् शूलः पतङ्गान् इव पावकः तान् दृष्ट्वा भस्मसाद्भूतान् शूलसंस्पर्शचूर्णितान् सायकानन्तरिक्षस्तान् राघवः क्रोधमाहरत् सता मातलिना नीतां शक्तिं वासवसम्मतां जग्राह परमक्रुद्धः राघवः रघुनन्दनः सा तोलिता बलवता शक्तिः घण्टाकृतस्वनां नभस्प्रज्वालयामास युगान्त उल्केव सप्रभा सा क्षिप्ता राक्षसेन्द्रस्य तस्मिन् शूले पपातः भिन्नः शक्त्या महान् शूलः निपपात गतद्युतिः निर्विभेद ततो बाणैः हयान् अस्य महाजवान् रामः तीक्ष्णैः महावेगैः वज्रकल्पैः अजिग्मगैः निर्विभेद उरसीत् तदा रावणं निशितैः शरैः राघवः परम आयत्तः ललाटे त्रिभिः स शरैः भिन्न सर्वाङ्गः गात्र प्रसृत शोणितः राक्षसेन्द्रः समूहस्थः फुल्ल अशोक इव आबभौ स रामबाणैः अतिविद्धगात्रः निशाचरेन्द्रः शतज आर्द्रगात्रः जगामखेदं च सम् आजमध्ये क्रोधं च चक्रे सुभृशं तदानीम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 2अधिकशततमः सर्गः सीतारामाभ्यां नमः 3अधिकशततमः सर्गः सतूतेन तदा क्रोधात् काकुस्तेन अर्दितः भृशं रावणः समरश्लाघी महाक्रोधम् उपागमत् स दीप्तनयनः अमर्षात् चापमुद्यम्य वीर्यवान् अभ्यर्दयत् सुसंक्रुद्धः राघवं परम आहवे बाणधारा सहस्रैः तैः स तोयद इव अम्बरात् राघवं रावणः बाणैः तटाकम् इव पूरयन् पूरितः शरजालेन धनुर्मुक्तेन संयुगे महागिरिरिव अकम्प्यः काकुत्स्थः न प्रकम्पते स शरैः शरजालानि वारयन् समरे स्थितः गभस्तीनिव सूर्यस्य प्रतिजग्राह वीर्यवान् ततः शरसहस्राणि क्षिप्रहस्तः निशाचरः निजगान उरसी क्रुद्धः राघवस्य महात्मनः स शोणितं समादिग्धः समरे लक्ष्मण अग्रजः दृष्टः पुल्ल इव अरण्ये सुमहान् किंशुकद्रुमः शर अभिघातसंरब्धः सो अभिजग्राह सायकान् काकुत्स्थः सुमहातेजा युगान्त आदित्यवर्चसः ततो अन्योन्यं सुसंरब्धौ तौ उभौ राम रावणौ शर अन्धकारे समरे न उपलक्ष्यतां तदा
ततः क्रोधसमाविष्टः रामः दशरथात्मजः उवाच रावणं वीरः प्रहस्य परुषं वचः मम भार्या जनस्थानात् अज्ञानात् राक्षस अधमा हृता ते विवशा तस्मात् त्वं न असि वीर्यवान् मया वीरहितां दीनां वर्तमानां महावने वैदेहीं प्रसवं हृत्वा शूरो अहमिति मन्यसे स्त्रीषु विनाथासु परदार अभिमर्शनं कृत्वा खा पुरुषं कर्म शूरो अहमिति मन्यसे भिन्नमर्याद निर्लज्ज चरित्रेषु अनवस्थित दर्पात् मृत्युम् उपादाय शूरः अहमिति मन्यसे शूरेण धनदभ्रात्रा बलैः समुदितेन च श्लाघनीयं मत्कर्म यशस्यं च कृतं त्वया उत्सेखेन अभिपन्नस्य गर्हितस्य अहितस्य च कर्मणः प्राप्नुहि इदानीं तस्य अद्य सुमहत्फलं शूरो अहमिति च आत्मानम् अवगच्छसि दुर्मते नैव लज्जा अस्ति ते सीतां चौरवत् व्यपकर्षतः यदि मत्सन्निधौ सीता दर्शिता स्यात् त्वया बलात् भ्रातरं तु करं पश्येः तदा मत्सायकैः हतः दिष्ट्या असि मम मन्दात्मन् चक्षुः विषयमागतः अद्य त्वां सायकैस्तीक्ष्णैः नयामि यमसादनम् अद्य ते मत्शरैः छिन्नं शिरः ज्वलितकुण्डलं क्रव्यादाः व्यपकर्षन्तु विकीर्णं रणपांसुषु निपत्य उरसि गृद्राः ते चितौ क्षिप्तस्य रावण पिबन्तु रुधिरं तर्षात् बाणशल्य अन्तर उत्थितम् अद्य मद्बाणभिन्नस्य गत असोः पतितस्य ते कर्षन्तु अन्त्राणि पतगाः गरुत्मन्त इव उरगान् इत्येवं स वदन् वीरः रामः शत्रुनिबर्हणः राक्षसेन्द्रं समीपस्थं सरवर्षैः अवाकिरत् बभूव द्विगुणं वीर्यं बलं हर्षश्च संयुगे रामस्य अस्त्रबलं चैव शत्रोः निधनकाङ्क्षिणः प्रादुर्बभूवुः अस्त्राणि सर्वाणि विदितात्मनः प्रहर्षाच्च महातेजाः शीघ्रहस्ततरो अभवत् शुभानि एतानि चिह्नानि विज्ञाय आत्मगतानि सः भूय एव आर्दयत् रामः रावणं राक्षस अन्तकृत हरीणां च अश्मनिकरैः शरवर्षैश्च राघवात् हन्यमानः दशग्रीवः विगूर्णहृदयः अभवत् यदा च शस्त्रं न आरेभे न चकर्ष शरासनं न अस्य प्रत्यकरोद्वीर्यं विक्लवेन अन्तरात्मना क्षिप्ताः च आशु शराः तेन शस्त्राणि विविधानि च मरणार्थाय वर्तन्ते मृत्युकालः अभ्यवर्तत सूतस्थो रथनेता अस्य तद् अवस्थं निरीक्षतं शनैः युद्धात् असम्भ्रान्तः रथं तस्य अपवाहयत् रथं च तस्यात् जवेन सारथिः निवार्य भीमं जलधस्वनं तदा जगाम भीत्या समरात्मैः पतिं निरस्तवीर्यं पतितं समीक्ष्य इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 3अधिकशततमः सर्गः सीतारामाभ्यां नमः। 4अधिकशततमः सर्गः सतो मोहात् सुसंक्रुद्धः कृतान्तबलचोदितः क्रोधसंरक्तनयनः रावणः सुतमब्रवीत् हीनवीर्यमिव अशक्तं पौरुषेण विवर्जितं भीरुं लघुम् असत्त्वं विहीनम् इव तेजसा विमुक्तम् इव मायाभिः अस्त्रैः इव बहिष्कृतं माम् अविज्ञाय दुर्बुद्धे स्वया बुद्ध्या विचेष्टसे किमर्थं माम् अवज्ञाय मच्छन्दम् अनवेक्ष्य च त्वया शत्रुसमक्षं मे रतो अयम् अपवाहितः त्वया अद्य हि मम अनार्य चिरकालम् उपार्जितं यशो वीर्यं च तेजश्च प्रत्ययश्च विनाशितः शत्रोः प्रख्यातवीर्यस्य रञ्जनीयस्य विक्रमैः पश्यतः युद्धलब्धो अहं कृतः कापुरुषः त्वया यत्त्वं कथमिदं मोहात् न चेद्वहसि दुर्मते सत्यो अयं प्रतितर्को मे परेण त्वम् उपस्कृतः न हि तद्विद्यते कर्म सुहृदः हितकाङ्क्षिणः रिपूणां सदृशं तु एतद् यत्त्वया एतद् अनुष्ठितं निवर्तय रथं शीघ्रं यावत् न अपैति मे रिपुः यदि वा अद्युषिते असि त्वं स्मर्यते यदि मे गुणः एवं पुरुषमुक्तस्तु हितबुद्धिः अबुद्धिना अब्रवीत् रावणं सूतः हितं स अनुनयं वचः न भीतोऽस्मि न मूढोऽस्मि न उपजप्तो अस्मि शत्रुभिः न प्रमत्तः न निस्नेहः विस्मृता न च सत्क्रिया मया तु हितकामेन यशश्च परिरक्षता स्नेहप्रस्कन्नमनसा हितम् इति अप्रियं कृतं न अस्मिन् अर्थे महाराज त्वं मां प्रियहिते रथं कश्चित् लघुरिव
अनार्यः दोषतः गन्तुमर्हसि श्रूयतां प्रति दास्यामि यन्निमित्तं मया रतः नदीवेग इव अम्बोभिः संयुगे विनिवर्तितः श्रमं तव अवगच्छामि महता रणकर्मणा न हि ते वीर्यसौमुख्यं प्रकर्षं न उपराधये रथ उद्वहन किन्नाश्च भग्ना मे रथवाजिनः दीना धर्मपरिश्रान्ताः गावः वर्षहता इव निमित्तानि च भूयिष्ठं यानि प्रादुर्भवन्ति नः तेषु अभिपन्नेषु लक्ष्यामि अप्रदक्षिणं देशकालौ च विज्ञेयौ लक्षणानि इङ्गितानि च दैन्यं हर्षश्च खेदश्च रतिनश्च बलाबलं स्थलनिम्नानि भूमेश्च समानि विषमाणि च युद्धकालश्च विज्ञेयः परस्य अन्तरदर्शनम् उपयाने च स्थानं प्रति अपसर्पणं सर्वमेतद् रथस्थेन ज्ञेयं रथकुटुम्बिना तव विश्रामहेतोः तु तथा येषां रथवाजिनां रौद्रं वर्जयता खेदं क्षमं कृतम् इदं मया स्वेच्छया न मया वीर रथो अयम् अपवागितः भर्तुः स्नेहपरीतेन मया इदं यत्कृतं प्रभो आज्ञापय यथा तत्त्वं वक्ष्यसि अरिनिषूदन तत् करिष्यामि अहं वीर गत अनृण्येन चेतसा सन्तुष्टः तेन वाक्येन रावणः तथा तस्य सारथेः प्रशस्य येनं बहुविधं युद्धलुब्धः अब्रवीतिदं रथं शीघ्रम् इमं सूत राघव अभिमुखं नय न अहत्वा समरे शत्रून् निवर्तयिष्यामि रावणः एवमुक्त्वा रथस्थस्य रावणः राक्षसेश्वरः ददौ तस्य शुभं हि एकं हस्ताभरणमुत्तमं श्रुत्वा रावणवाक्यानि सारथिः सन्न्यवर्तत ततो द्रुतं रावणवाक्यचोदितः प्रचोदयामास हयान् स सारथिः स राक्षसेन्द्रस्य ततो महारथः क्षणेन रामस्य रण अग्रतो अभवत् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 4 सर्गः सीतारामाभ्यां नमः। 5 सर्गः ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुम् अभ्यागतो रणम् उपागम्य अब्रवीत् राममार्गस्थ्यः भगवान् तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् हरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हि एष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनतः कालो यमः सोमो हि अपाम्पतिः पितरो वसवः साध्याः अश्विनौ मरुतो मनुः वायुर्वन्निप्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेतादिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनशम्भुः त्वष्टा मार्ताण्डक अंशुमान् हिरण्यगर्भ शिशिरः तपनो भास्करो रविः अग्निगर्भो अदितेः पुत्रः शङ्करशिशिरनाशनः व्योमनाथः तमोभेदी ऋग्यजुस्सामपारगः धनुर्विष्टिपां मित्रः विन्द्यावीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभव उद्भवः नक्षत्रग्रहताराणामधिपः विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरवे पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय च प्रचण्डाय नमोऽस्तु ते ब्रह्म ईशान अच्युत ईशाय सूराय आदित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नाय अमितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नाशयति येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैव अग्निहोत्रं च फलं चैव अग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः येन मापत्सु कृत्सेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् न अवसीदति राघवः
पूजयस्व येनम् एकाग्रह देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यति अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततो अगस्त्यः जगामस यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको अभवत् तदा धारयामस सुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा इदं परं हर्षम् अवाप्तवान् त्रिराच्छम्य शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं सर्वयत्नेन महता वृतः तस्य वधे अभवत् अत रविरविदन्निरीक्ष्य रामं मुदितमना परमं प्रहर्ष्यमाणः निश्चरपतिः संशयं विदित्वा सुरगणमध्ये गतो वचस्त्वरेति। श्रीमद्रामायणे वाल्मीकि आदिकाण्डे 5+100तमः सर्गः। सीतारामाभ्यां नमः। 6+100तमः सर्गः। सारथिः स रथं हृष्टः परसैन्यप्रदर्शनं गन्धर्वनगर आकारं समुच्छ्रित पताकिनं युक्तं परमसम्पन्नैः वाजिभिः हेममालिभिः युद्धोपकरणैः पूर्णं पताकाध्वजमालिनं ग्रसन्तमिव आकाशं नादयन्तं वसुन्धरां प्रणाशं परसैन्यानां स्वसैन्यस्य प्रहर्षणं रावणस्य रथं क्षिप्रं चोदयामास सारथिः तम् आपतन्तं सहसा स्वनवन्तं महाध्वजं रथं राक्षसराजस्य नरराजः ददर्शः कृष्णवाजिसमायुक्तं युक्तं रौद्रेण वर्चसा दीप्यमानमिव आकाशे विमानं सूर्यवर्चसं तडित्पताका गहनं दर्शित इन्द्र आयुधप्रभं शरदारा विमुच्यन्तं दाराधरमिव अम्बुदं स दृष्ट्वा मेघसङ्काशम् आपतन्तं रथं रिपोः गिरेः वज्र अभिमृष्टस्य धीर्यतः सदृशस्वनं विस्फारयन् वै वेगेन बालचन्द्र आनतं धनुः उवाच मातलिं रामः सहस्राक्षस्य सारथिं मातले पश्य सम्रब्धम् आपतन्तं रथं रिपोः यथा अपसव्यं पतता वेगेन महता पुनः समरे हन्तुम् आत्मानं तथा अनेन कृतामतिः तद् अप्रमादम् आतिष्ठ प्रत्युद्गच्छ रथं रिपोः विध्वंसयितुम् इच्छामि वायुः मेघमिव उत्थितम् अविक्लवम् असम्भ्रान्तम् अव्यग्रहृदयक्षणं रश्मिसञ्चारनियतं प्रचोदय रथं द्रुतं कामं न त्वं समादाय देयः पुरन्दररथो उचितः युत्सुः अहमेकाग्रः स्मारये त्वां न शिक्षये परितुष्टः स रामस्य तेन वाक्येन मातलिः प्रचोदयामास रथं सुरसारथिरुत्तमः अपसव्यं ततः कुर्वन् रावणस्य महारथं चक्रसम्भूतरजसा रावणं अवधूनयत् ततः क्रुद्धः दशग्रीवः ताम्रविस्फारित ईक्षणः रथप्रतिमुखं रामं सायकैः अवधूनयत् दर्शन अमर्षितः रामः धैर्यं रोषेण लम्बयन् जग्राह सुमहावेगम् ऐन्द्रं युधिष्ठिरासनं शरांश्च सुमहावेगान् सूर्यरश्मिसमप्रभान् तद् ऊढं महत् युद्धम् अन्योन्यवधकाङ्क्षिणोः परस्पर अभिमुखयोः तृप्तयोः इव सिंहयोः ततो देवाः स गन्धर्वाः सिद्धाश्च परमऋषयः समीयुः द्वैरथं द्रष्टुं रावणक्षयकाङ्क्षिणः सम् उत्पेतुः अथ उत्पाताः दारुणा रोमहर्षणाः रावणस्य विनाशाय राघवस्य उदयाय च वर्षरुधिरं देवः रावणस्य रथोपरि वाता मण्डलिनः तीव्राः अपसव्यं प्रचक्रमुः महद्गृद्रबलं च अस्य ब्रह्ममाणं नभस्थले येन रथो याति तेन प्रधावति सन्ध्यया च आवृता लङ्का जबा पुष्पनिकाशया दृश्यते सम्प्रदीप्ता इव दिवसे अपि वसुन्धरा स निर्गाता महोल्काश्च सम्प्रपेतुः महास्वनाः विषादयन्स्ते रक्षांसि रावणस्य तदा अहिताः रावणश्च यतः तत्र प्रचचाल वसुन्धरा रक्षसां च प्रहरतां गृहीता इव बाहवः ताम्राः पीताः स्थिताः श्वेता पतिता सूर्यरश्मयः दृश्यन्ते रावणस्य अग्रे पर्वतस्य इव धातवः गृध्रैः अनुगताश्च अस्य वमन्त्यः ज्वलनं मकैः प्रणेदुः मुखम् ईक्षन्त्यः संरब्धम् अशिवं शिवाः प्रतिकूलं ववायुरणे पांसून् सम् उत्किरन् तस्य राक्षसराजस्य कुर्वन् दृष्टिविलोपनं निपेतुः इन्द्र अशनयः सैन्ये च अस्य समन्ततः दुर्विषह्य स्वराः घोराः विना जलधरा उदयम्
विना जलधर उदयं दिशश्च प्रदिशश्चर्वाः बभूवुः तिमिर आवृताः पांसु वर्षेण महता दुर्दर्शं च नभो अभवत् कुर्वन्त्यः कलहं घोरं सारिकाः तद्रतं प्रति निपेतुः शतशः तत्र दारुणारुताः जगनेभ्यः स्फुलिङ्गाश्च नेत्रेभ्यः अश्रूणि सन्ततं मुमुचुः तस्य तुरगाः तुल्यम् अग्निं च वारि च एवं प्रकारा बहवः समुत्पाता भयावहाः रावणस्य विनाशाय दारुणाः सम्प्रजज्ञिरे रामस्य अपि निमित्तानि सौम्यानि च शिवानि च बभूवुः जयशंसीनि प्रादुर्भूतानि सर्वशः निमित्तानि इह सौम्यानि राघवः स्वजयाय च दृष्ट्वा परमसंहृष्टः कथं मेने च रावणं ततो निरीक्ष्य आत्मगतानि राघवः रणे निमित्तानि निमित्तकोविदः जगामहर्षं च परां च निर्वृत्तिं चकार युद्धे हि अधिकं च विक्रमम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे षडधिकशततमः सर्गः सीतारामाभ्यां नमः। सप्ताधिकशततमः सर्गः ततः प्रवृत्तं सुक्रूरं रामरावणयोः तदा सुमहद्वैरथं युद्धं सर्वलोकभयावहं ततो राक्षससैन्यं च हरीणां च महद्बलं प्रगृहीत प्रकरणं निश्चेष्टं समवर्तत सम्प्रयुद्धौ तु तौ दृष्ट्वा बलवत् नर राक्षसौ व्याक्षिप्तहृदयाः सर्वे परं विस्मयमागताः नानाप्रकरणैः व्यग्रैः भुजैः विस्मितबुद्धयः तस्थुः प्रेक्ष्य सङ्ग्रामं न अभिजग्मुः परस्परं राक्षसां रावणं चापि वानराणां च राघवं पश्यतां विस्मित अक्षाणां सैन्यं चित्रमिव अबभौ तौ तु तत्र निमित्तानि दृष्ट्वा रावणौ कृतबुद्धि स्थिरम् अमर्षौ युयुधाते हि अभीतवत् जेतव्यम् इति काकुत्स्थः मर्तव्यम् इति रावणः धृतौ स्ववीर्यसर्वस्वं युद्धे अदर्शयतां ततः क्रोधात् दशग्रीवः शरान् सन्धाय वीर्यवान् मुमोच ध्वजम् उद्दिश्य राघवस्य रथे स्थितं ते शराः तम् अनासाद्य पुरन्दर रथध्वजं रथशक्तिं परामृश्य निपेतुः धरणीतले ततो रामोऽपि संक्रुद्धः चापमाकृष्य वीर्यवान् कृतप्रतिकृतं कर्तुं मनसा सम्प्रचक्रमे रावणध्वजम् उद्दिश्य मुमोच निशितं शरं महासर्पमिव असह्यं ज्वलन्तं स्वेन तेजसा रामश्चिक्षेप तेजस्वी केतुम् उद्दिश्य सायकं जगाम च महीं चित्वा दशग्रीवध्वजं शरः स निकृत्तः अपतद्भूमौ ध्वजस्य उन्मथनं दृष्ट्वा रावणः स महाबलः सम्प्रदीप्तः अभवत् क्रोधात् अमर्षात् प्रादहन्निव स रोषवशमापन्नः शरवर्षं ववर्षः रामस्य तुरगान् दीप्तैः शरैः विव्याध रावणः ते दिव्याहरयः तत्र न अस्खलन् न अपि बभ्रमुः बभूवुः स्वस्थहृदयाः पद्मनालैः इव आहताः तेषाम् असम्भ्रमं दृष्ट्वा वाजिनं रावणः तदा भूय एव सुसंक्रुद्धः शरवर्षमुमोचः गदाश्च परिगांश्चैव चक्राणि मुसलानि च गिरिशृङ्गानि वृक्षांश्च तथा शूलपरश्वदान् मायाविहितमेतत्तु शस्त्रवर्षमपातयत् सहस्रशः तदा बाणान् अश्रान्त हृदय उद्यमः तुमुलं त्रासजननं प्रतिस्वनं तद्वर्षम् अभवत् युद्धे न एकशस्त्रमयं महत् विमुच्य राघवरथं समन्ताद् वानरे बले सायकैः अन्तरिक्षं च चकार निरन्तरं मुमोच च दशग्रीवः निस्सङ्गेन अन्तरात्मना विआयच्छमानं तं दृष्ट्वा तत्परं रावणं रणे प्रहसन् इव काकुत्स्थः सन्ददे निशितान् शरान् स मुमोच ततो बाणान् शतशः अथ सहस्रशः तान् दृष्ट्वा रावणः चक्रे स्वशरैः कं निरन्तरं ताभ्यां नियुक्तेन तदा शरवर्षेण भास्वता शरबद्धम् इव आभाति द्वितीयं भास्वदम्बरं न अनिमित्तः अभवत् बाणः न अनिर्बेधा च न निष्फलः अन्योन्यम् अभिसंहत्य निपेतुः धरणीतले तथा विसृजतः बाणान् रामरावणयोः मृदे प्रायुध्येताम् अविच्छिन्नम् अस्यन्तौ सव्यदक्षिणं प्रायुध्येताम् अविच्छिन्नम् अस्यन्तौ सव्यदक्षिणं चक्रतुश्च शर ओगैः अनिरुच्छ्वासम् इव अम्बरं रावणस्य हयान् रामस्य रावणः जगनतुः तौ तदा अन्योन्यं कृत
अनुकृतकारिणौ एवं तु तौ सुसंकृतौ चक्रतुः युद्धम् उत्तमं मुहूर्तमभवत् युद्धं तुमुलं रोमहर्षणं तौ तदा युध्यमानौ तु समरे रामरावणौ तदृशुः सर्वभूतानि विस्मितेन अन्तरात्मना अर्धयन्तौ तु समरे तयोः तौ स्यन्दनोत्तमौ परस्परम् अभिक्रुद्धौ परस्परम् अभिद्रुतौ परस्परवदे युक्तौ घोररूपौ बभूवतुः मण्डलानि च भीतिश्च प्रत्यागतानि च दर्शयन्तौ बहुविधां सूतौ सारथ्यजां गतिम् अदर्शयन् रावणं रामः राघवं चापि रावणः गतिवेगं समापन्नौ निवर्तने क्षिपतोः शतजालानि तयोः तौ स्यन्दनोत्तमौ चेरतौ संयुगमहीं स आसारौ जलदौ इव दर्शयित्वा तदा तौ तु गतिं बहुविधां रणे परस्परस्य अभिमुखौ पुनरेव च तस्ततुः धुरं दुरेण रतयोः वक्त्रं वक्त्रेण वाजिनां पताकाश्च पताकिभिः समीयुः स्थितयोः तदा रावणस्य ततो रामः धनुर्मुक्तैः शितैशरैः चतुर्भिः चतुरोदीप्तान् हयान् प्रति अपसर्पयत् स क्रोधवशमापन्नः हयानाम् अपसर्पणे मुमोच निशितान् बाणान् राघवाय दशाननः सो अतिविद्धः बलवता दशग्रीवेण राघवः जगाम न विकारं च न चापि व्यथितो अभवत् चिक्षेप च पुनर्बाणान् वज्रसारं समस्वनान् सारथिं वज्रहस्तस्य समुद्दिश्य दशाननः मातलेखे तु महावेगः शरीरे पतिताशराः न सूक्ष्मम् अपि सम्मोहं व्यतां वा प्रददुः युधि तया दर्शनया क्रुद्धः मातलेखे न तथा आत्मनः चकारशरजालेन राघवः विमुखं रिपुं 20-30-षष्ठिं शतशो सहस्रशः मुमोच राघवः वीरः सायकान् स्यन्दने रिपोः रावणो अपि ततः क्रुद्धः रतस्थः राक्षसेश्वरः गदामुसलवर्षेण रामं प्रत्यर्दयत् रणे तत्प्रवृत्तं पुनर्युद्धं तुमुलं रोमहर्षणं गदानामुसलानां च परिगाणां च निस्वनैः शराणां पुङ्कवातैश्च क्षुभिदाः सप्तसागराः क्षुब्धानां सागराणां च पातालतलवासिनः विददानवाः सर्वे पन्नगाश्च सहस्रशः चकम्पे मेदिनी कृष्ण स शैलवनकानना भास्करः निष्प्रभश्च आसीत् न भवोचापि मारुतः ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः चिन्तामापेदिरे सर्वे स किन्नरमहोरगाः स्वस्ति गोब्राह्मणेभ्यस्तु लोकाः तिष्ठन्तु शाश्वताः जयतां राघव संकेश रावणं राक्षसेश्वरम् एवं जबन्धः अपश्यन्ते देवाः स ऋषिगणाः तदा रामरावणयोः युद्धं सुघोरं रोमहर्षणं गन्धर्व अप्सरसां संगाः दृष्ट्वा युद्धम् अनुपमं गगनं गगनाकारं सागरः सागरोपमः रामरावणयोः युद्धं रामरावणयोरिव एवं ब्रुवन्तः ददृशुः तद् युद्धं रामरावणं ततः क्रोधात् महाबाहो रघूणां कीर्तिवर्धनः सन्धाय धनुषा रामः शरम् आशीविशोपमो रावणस्य शिरो अचिनत् श्रीमत् ज्वलितकुण्डलं तच्छिरः पतितं भूमौ द्रष्टुं लोकैः त्रिभिः तदा तस्य एव सदृशं च अन्यत् रावणस्य उत्थितं शिरः तत्क्षिप्तं क्षिप्रहस्तेन रामेण क्षिप्रकारिणा द्वितीयं रावणशिरश्चिह्नं सम्यति सायकैः चिह्नमात्रं तु तत्शीर्धं पुनरेव प्रदृश्यते तदपि अशनिसङ्काशैः चिह्नं रामस्य सायकैः एवमेव शतं चिह्नं शिरसां तुल्यवर्चसां न चैव रावणस्य अन्तः दृश्यते जीवितक्षये ततः सर्व अस्त्रवित् वीरः कौसल्यानन्दवर्धनः मार्गणैः बहुभिः चिन्तयामास राघवः मारीचः निगतः यैस्तु करः यैः तु स दूषणः क्रौञ्चावठे विराधः तो कबन्धः दण्डकावने यैः सालागिरयः भग्नाः वाली च क्षुभितः अम्बुधिः ते इमे सायकाः सर्वे युद्धे प्रत्यायिका मम किं नु तत्कारणं येन रावणे मन्दतेजसः इति चिन्तापरश्च आसीत् अप्रमत्तश्च संयुगे ववर्षशतवर्षाणि राघवः रावणउरसि रावणोऽपि ततकृतः रतस्थः राक्षसेश्वरः गदामुसलवर्षेण रामं प्रत्यर्दयत् रणे तत्प्रवृत्तं महद्युद्धं तुमुलं रोमहर्षणम् अन्तरिक्षे च भूमौ च पुनश्च गिरिमूर्धनि दैवदानवयक्षाणां पिशाच उरगराक्षसां पश्यतां तन्महद्युद्धं सर्वरात्रम् अवर्तत नैव रात्रिं च न दिवसं न मुहूर्तं न च क्षणं रामरावणयोः युद्धं विरामम् उपगच्छति दशरथसुत राक्षसेन्द्रयोः तयोः जयम् अनवेक्ष्य रणे च राघवस्य सुरवररथसारथिः महात्मा
रणरथरामम् उवाच वाक्यमाशु इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 7 सर्गः सीतारामाभ्यां नमः। 8 सर्गः अथ संस्मारयामास मातली राघवं तदा अजानन् इव किं वीर त्वम् एवम् अनुवर्तसे विसृज अस्मै वदाय त्वम् अस्त्रं पैतामहं प्रभो विनाशकालः कथितः यः सुरैः स अद्य वर्तते ततः संस्मारितः रामः तेन वाक्येन मातलेः जग्राह स शरं दीप्तं निःश्वसन्तं विवव्रगं यं तस्मै प्रथमं प्रादात् अगस्त्यः भगवान् ऋषिः ब्रह्मदत्तं महद्बाणम् अमोघं युधिवीर्यवान् ब्रह्मणा निर्मितं पूर्वम् ऐन्द्रार्थम् अमित ओजसा दत्तं सुरपतेः पूर्वं त्रिलोक जयकाङ्क्षिणः यस्य वाजेषु पवनः फले पावकभास्करौ शरीरम् आकाशमयं गौरवे मेरुमन्दरौ जाज्वल्यमानं वपुषा सुपुङ्गं हेमभूषितं तेजसा सर्वभूतानां कृतं भास्करवर्चसं स धूममिव कालाग्निं दीप्तमाशीविशोपमं नरनाग अश्ववृन्दानां भेदनं क्षिप्रकारिणं द्वाराणां परिगाणां च गिरीणां चापि भेदनं नानारुद्रदिग्धाङ्गं मेधोदिग्धं सुदारुणं वज्रसारं महानादं नाना समितिदारुणं सर्ववित्रासनं भीमं श्वसन्तं इव पन्नगं कङ्कगृध्रबकानां च गोमायुर्गणरक्षसां नित्यभक्षप्रदं युद्धे यमरूपं भयावहं नन्दनं वानरेन्द्राणां राक्षसाम् अवसादनं वाजितं विविधैः वाजैः चारुचित्रैः गरुत्मतः तम उत्तम इषुं लोकानां इक्ष्वाकु भयनाशनं द्विषतां कीर्तिहरणं प्रकर्षकरम् आत्मनः अभिमन्त्र्य ततो रामः तं महा इषुं महाबलः वेदप्रोक्तेन विधिना सन्ददे कार्मुके बलि तस्मिन् सन्दीयमाने तु राघवेण शरोत्तमे सर्वभूतानि सन्त्रेषु चचाल च वसुन्धरा स रावणाय संक्रुद्धः भृशम् आयम्य कार्मुकं चिक्षेप परमायत्तः शरं मर्मविदारणं स वज्र इव दुर्दर्शः वज्रिबाहु विसर्जितः कृतान्त इव च अवार्यः न्यपतत रावण उरसी स विसृष्टः महावेगः शरीर अन्तकरः परः बिभेद हृदयं तस्य रावणस्य दुरात्मनः रुधिराक्तः स वेगेन शरीर अन्तकरः शरः रावणस्य हरन् प्राणान् विवेश धरणीतलं स शरः रावणं हत्वा रुधिर आर्द्रकृतच्छविः कृतकर्मा निभृतवत् स तूणीं पुनराविशत् तस्य हस्तात् हतस्य आशु कार्मुकं तत् स सायकं निपपात सः प्राणैः भ्रश्यमानस्य जीवितात् गत असुः भीमवेगः तु नैऋत इन्द्रः महाद्युतिः पपात स्यन्दनात् भूमौ वृत्रः वज्रहतो यतः तं दृष्ट्वा पतितं भूमौ हतशेषा निशाचराः हतनाथाः भयत्रस्ताः सर्वतः सम्प्रद्रुवुः नर्दन्तश्च अभिपेतुः तान् वानरात् द्रुमयोधिनः दशग्रीववधं दृष्ट्वा वानरा जितकाशिनः अर्दिता वानरैः हृष्टैः लङ्काम् अभ्यपतन् भयात् हत आश्रयत्वात् करुणैः बाष्पप्रस्रवणैः मुखैः ततो विनोदिः संहृष्टाः वानरा जितकाशिनः वदन्तः राघवजयं रावणस्य च तद्वदम् अन्तरिक्षे व्यनदत् सौम्य त्रिदश दुन्दुभिः दिव्यगन्धवहः तत्र मारुतः सुसुखो बभौ निपपात अन्तरिक्षात् च पुष्पवृष्टिः तदा भुवि किरन्ति राघवरतं दुरवाप मनोहरा राघवस्तव संयुक्ताः गगने च विशुश्रुवे साधु साधु इति वाग् अग्रया देवतानां महात्मना आविवेश महान् हर्षः देवानां चारणैः सह रावणे निकटे रौद्रे सर्वलोकभयङ्करे ततः सकामं सुग्रीवम् अङ्गदं च विभीषणं चकार राघवः प्रीतः हत्वा राक्षसपुङ्गवं तद् प्रजग्मुः प्रशमं मरुद्गणाः दिशः प्रसेदुः विमलं नभो अभवत् मही च कम्पे न च मारुतो बभौ स्थिरप्रभश्च अपि अभवत् दिवाकरः ततस्तु सुग्रीव विभीषण गदाः सुहृद विशिष्टाः सह लक्ष्मणस्तदा समेत्य हृष्टाः विजयेन राघवं रणे अभिरामं विधिना अभ्यपूजयन् सतो निखतरिपुः स्थिरप्रतिज्ञः स्वजनबल अभिवृतः रणे बभूव रघुकुलनृपनन्दनः महौजाः त्रिदशगणैः अभिसंवृतः महेन्द्रः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 8 सर्गः सीतारामाभ्यां नमः। 9 सर्गः
भ्रातरं निहतं दृष्ट्वा शयानं निर्जितं रणे शोकवेगपरीतात्मा विललाप विभीषणः वीरविक्रान्तविख्यात प्रवीण नयकोविद महार्घशयनोपेत किं शेषे निहतो भुवि निक्षिप्य दीर्घौ निश्चेष्टौ भुजौ अङ्गदभूषितौ मुकुटेन अपवृत्तेन भास्कर आकारवर्चसा तदिदं वीर सम्प्राप्तं यन्मया पूर्वमीरितं काममोहपरीतस्य यत्तन्न रुचितं तव यन्न दर्पात् प्रहस्तः वा न इन्द्रजित् न अपरे जनाः न कुम्भकर्णः अतिरथः न अतिकायः नरान्तकः न स्वयं बहु मन्येताः तस्य उदर्कः अयम् आगतः गतसेतुः सुनीतानां गतः धर्मस्य विग्रहः गतः सत्त्वस्य संक्षेपः सुहस्तानां गतिः गता आदित्यः पतितः भूमौ मग्नः तमसि चन्द्रमाः चित्रभानुः प्रशान्त अर्चिः व्यवसायः निरुद्यमः अस्मिन् निपतिते वीरे भूमौ शस्त्रभृतां वरे किं शेषम् इह लोकस्य गतसत्त्वस्य सम्प्रति रणे राक्षसशार्दूले प्रसुप्त इव पांसुषु धृतिप्रवाळ प्रसव अग्रय पुष्पः तपोबलः शौर्यनिबद्धमूलः रणे महान् राक्षसराजवृक्षः सम्मर्दितः राघवमारुतेन तेजो विषाणः कुलवंशवंशः कोपप्रसाद अपरगात्रहस्तः इक्ष्वाकुसिंह अवगृहीतदेहः सुप्तः चितौ रावणगन्धहस्ति पराक्रम उत्साह विजृम्भित अर्चिः निःश्वासधूमः स्वबलप्रतापः प्रतापवान् संयति राक्षस अग्निः निर्वापितः रामपयोदरेण सिंहऋक्षलाङ्गूल ककुद्विषाणः पर अभिजित गन्धवाहः रज्जो वृषश्चापलकर्णचक्षुः क्षितीश्वर व्याघ्रहतः अवसन्नः वदन्तं हेतुमद्वाक्यं परिदृष्टार्थनिश्चयं रामः शोकसमाविष्टम् इति उवाच विभीषणं न अयं विनष्टः निश्चेष्टः समरे चण्डविक्रमः अत्युन्नतमहोत्साहः पतितः अयम् अशङ्कितः नैवं विनष्टाः शोचन्ते क्षत्रधर्मव्यवस्थिताः वृद्धिम् आशंसमानाये निपतन्ति रणाजिरे येन स इन्द्राः त्रयः लोकाः त्रासिता युधि धीमता तस्मिन् कालसमायुक्ते न कालः परिशोचितुं न एकान्तविजयः युद्धे भूतपूर्वः कदाचन परैः वा हन्यते वीरः परान् वा हन्ति संयुगे इयं हि पूर्वैः सन्दिष्टाः गतिः क्षत्रियसम्मताः क्षत्रियः निगतः संख्ये न शोच इति निश्चयः तदेवं निश्चयं दृष्ट्वा तत्त्वमास्थाय विज्वरः यदि इह अनन्तरं कार्यं कल्प्यं तद् अनुचिन्तय तम् उक्तवाक्यं विक्रान्तं राजपुत्रं विभीषणः उवाच शोकसन्तप्तः भ्रातुर्हितम् अनन्तरं यो अयं विमर्देषु अविभग्नपूर्वः सुरैः समस्तैरपि वासवेन भवन्तमासाद्य रणे विभग्नः वेलामिव आसाद्य यथा समुद्रः अनेन दत्तानि वनीपकेषु भुक्ताश्च भोगाः निवृताश्च भृत्याः धनानि मित्रेषु समर्पितानि वैराणि अमित्रेषु च यापितानि एषः अहिताग्निश्च महातपाश्च वेदान्तगः कर्मसु च अग्रयशूरः एतस्य यत्प्रेतगतस्य कृत्यं तत्कर्तुमिच्छामि तव प्रसादात् स तस्य वाक्यैः करुणैर्महात्मा सम्बोधितः साधु विभीषणेन आज्ञापयामास नरेन्द्रसूनुः स्वर्गीयम् आधानम् अधीनसत्त्वः मरणान्तानि वैराणि निर्वृतं नः प्रयोजनं कियताम् अस्य संस्कारः ममापि एष यथा तव इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 9+100तमः सर्गः सीतारामाभ्यां नमः। 10+100तमः सर्गः रावणं निहतं श्रुत्वा राघवेण महात्मना अन्तःपुरात् विनिष्पेतु राक्षस्यः शोककर्षिताः वार्यमाणाः सुबहुशः वेष्टन्त्यः क्षितिपांसुषु विमुक्तकेश्यः शोकार्ताः गावः वत्सहता इव उत्तरेण विनिष्क्रम्य द्वारेण सह राक्षसैः प्रविश्य आयोधनं घोरं विचिन्वन्त्यः
हतं पतिम् आर्यपुत्र इति वादिन्यः हा नाथ इति च सर्वशः परिपेतुः कबन्ध अङ्कां महीं शोणितकर्दमां ता बाष्पपरिपूर्ण अक्ष्यः भर्तृशोकपराजिताः करिण्य इव नर्दन्त्यः करेण्वः हतयुतपाः ददृशुः ताः महाकाय महावीर्य महादितिं रावणं निहतं भूमौ नीलाञ्जनचयोपमं ताः पतिं सहसा दृष्ट्वा शयानं रणपांशुषु निपेतुः तस्य गात्रेषु छिन्ना वनलता इव बहुमानात् परिष्वज्य काचिदेनं रुरोधः चरणौ काचिद् आलम्ब्य काचित् कण्ठे अवलम्ब्य च उत्क्षिप्य च भुजौ काचित् भूमौ सुपरिवर्तते हतस्य वदनं दृष्ट्वा काचित् मोहमुपागमत् काचित् अङ्के शिरः कृत्वा रुरोध मुखम् ईक्षति स्नापयन्ति मुखं बाष्पैः तुषारैरिव पङ्कजम् एवमार्ताः पतिं दृष्ट्वा रावणं निहतं भुवि चुक्रुषुः बहुधा शोकात् भूयस्ताः पर्यदेवयन् येन वित्रासितः शक्रः येन वित्रासितः यमः येन वैश्रवणः राजा पुष्पकेण वियोजितः गन्धर्वाणां ऋषीणां च सुराणां च महात्मनां भयं येन रणे दत्तं सो अयं शेते रणे हतः असुरेभ्यः सुरेभ्यः वा पन्नगेभ्यः अपि वा तथा भयं यो न विजानाति तस्य इदं मानुषात् भयम् अवध्यः देवतानां यः तथा दानवरक्षसां हतः सो अयं रणे शेते मानुषेण पथादिना यो नः शक्यः सुरैः हन्तुं न यक्षैः न असुरैः तथा सो अयं कश्चिद् इव असत्वः मृत्युमर्थेन लम्बितः एवं वदन्त्यः रुरुदुः तस्य ताः दुःखिताः स्त्रियः भूय एव च दुःखार्ताः विलेपुश्च पुनः पुनः अश्रुण्वतातो सुहृदां सततं हितवादिनां मरणाय आकृता सीता राक्षसाश्च निपातिताः एता समम् इदानीं ते वयम् आत्मा च पातितः ब्रुवाणोऽपि हितं वाक्यम् इष्टः भ्राता विभीषणः दृष्टं परुषितः मोहात् त्वया आत्मवदकाङ्क्षिणा यदि निर्यातिता ते स्यात् सीता रामाय मैथिली न नः स्यात् व्यसनं घोरम् इदं मूलहरं महत् वृत्तकामः भवेद्भ्राता रामः मित्रकुलं भवेत् वयं च आविधवाः सर्वाः स कामा न च शत्रवः त्वया पुनः नृशंसेन सीतां संरुन्धता बलात् राक्षसा वयम् आत्मा च त्रयं तुल्यं निपातितं न कामकारः कामं वा तव राक्षसपुङ्गव दैवं चेष्टयते सर्वं हतं दैवेन हन्यते वानराणां विनाशो अयं राक्षसानां च ते रणे तव चैव महाबाहो दैवयोगात् उपागतः नैव अर्थेन च कामेन विक्रमेण च आज्ञया शक्यात् दैवगतिः लोके निवर्तयितुम् उद्यता विलेपुः एवं दीनाः ताः राक्षस अधिपयोषितः कुरर्यो इव दुःखार्ताः बाष्पर्याकुलेक्षणाः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये युद्धकाण्डे 10+100 सर्गः सीतारामाभ्यां नमः।